अथातो धूमपानविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः जत्रूर्ध्वकभवातोत्थविकाराणामजन्मने उच्छेदाय च जातानां पिबेद्धूमं सदात्मवान् तो मध्यः सतीक्ष्णश्च वाते वातकफे कफे योज्यो न रक्तपित्तार्तिविरिक्तोदरमेहिषु तिमिरोर्ध्वानिलाध्मा नरोहिणी दत्तबस्तिषु मत्स्यमद्यदधिक्षीरक्षौद्रस्नेहविशाशिषु शिरस्य भिहते पाण्डुरोगे जागरिते निशि रक्तपित्तान्ध्यबाधिर्यतृण्मूर्च्छामदमोहकृत् धूमो कालेति पीतो वा तत्र शीतो विधिर्हितः क्षुतजृम्भितविण्मूत्रस्त्रीसेवाशस्त्रकर्मणाम् हासस्य दन्तकाष्ठस्य धूममन्ते पिबेन्मृदुम् कालेष्वेषु निशाहारनावनान्ते च मध्यमम् निद्रानस्याञ्जनस्नानच्छर्दितान्ते विरेचनम् बस्तिनेत्रसमद्रव्यम् त्रिकोशम् कारयेदृजु मूलाग्रेऽङ्गुष्ठकोलास्थिप्रवेशम् धूमनेत्रकम् तीक्ष्णस्नेहनमध्येषु त्रीणि चत्वाति पञ्च च अङ्गुलानां क्रमात्पातुः प्रमाणेनाष्टकानि तत् ऋजूपविष्टस्तच्चेता विवृतास्य स्त्रिपर्ययम् पिधायच्छिद्रमेकैकम् धूमन्नासिकया पिबेत् प्राक्पिबेन्नासयोत्क्लिष्टे दोषे घ्राणशिरो गते उत्क्लेशनार्थं वक्त्रेण विपरीतं तु कण्ठगे मुखेनैवोद्वमेद्धूमन्नासया दृग्विघातकृत् आक्षेपमोक्षैः पातव्यो धूमस्त्रिभिस्त्रिभिः अह्नः पिबेत् सकृत् स्निग्धं द्विर्मध्यं शोधनं परम् त्रिश्चतुर्वा मृदौ तत्र द्रव्याण्यगुरुगुग्गुलु मुस्तस्थौणेयशैलेयनलदोषीरवालकम् वराङ्गकौन्तीमधुकबिल्वमज्जैलवालुकम् श्रीवेष्टकं सर्जरसोऽध्यामकं मदनं प्लवम् शल्लकीकुङ्कुमं माशायवाः कुन्दुरुकस्तिलाः फलानां साराणां मेदो मज्जावसाघृतम् शमने शल्लकीलाक्षा पृथ्वीका कमलोत्पलम् न्यग्रोधोदुम्बराश्वप्लक्षरोद्धृत्वचः सिता यष्टीमधुसुवर्णत्वक्पद्मकं रक्तयष्टिका गन्धाश्चाकुष्ठतगरास्त्ये ज्योतिष्मती निशा दशमूलमनोह्वालं लाक्षा श्वेता फलत्रयम् गन्धद्रव्याणि तीक्ष्णानि गणो मूर्धविरेचनः जले स्थितामहोरात्रमिषीकान् द्वादशाङ्गुलाम् पिष्टैर्धूमौषधैरेवं पञ्चकृत्वः प्रलेपयेत् वर्तिरङ्गुष्ठकस्थूलायवमध्या यथा भवेत् छायाविगर्भां स्नेहाभ्यक्तां यथा यथम् धूमनेत्रापि तन्पातुमग्निप्लुष्टां प्रयोजयेत् शरावसम्पुटच्छिद्रे नाडीन्यस्य दशाङ्गुलाम् अष्टाङ्गुलां वा वक्त्रेण कासवान् धूममापिबेत् कासश्वासः पीनसो विस्वरत्वं पूतिर्गन्धः पाण्डुताकेशदोषः कर्णास्याक्षिस्त्रावकण्ड्वर्तिजाड्यन्तन्द्राहिध्मा धूमपन्नस्पृशन्ति इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने धूमपानविधिर्नामैकविंशतितमोऽध्यायः।